ओम नमो भगवते वासुदेवाय। अथ अष्टत्रिंशत्तमोऽध्यायः। श्रीशुक उवाच अक्रूरोऽपि च तां रात्रिं मधुपुर्यां महामति उषित्वा रथमास्थाय प्रययौ नन्दगोकुलं गच्छन् पथि महाभागो भगवत्यम्बुजे क्षणे भक्तिं परामुपगत एवमेतदचिन्तयत् किं मया चरितं भद्रं किं तप्तं परमं तपः किं वाथाप्यर्हते दत्तं यद्रक्ष्याम्यद्य केशवं ममैतद्दुर्लभं मन्य उत्तमश्लोकदर्शनं विषयात्मनो यथा ब्रह्मकीर्तनं शूद्रजन्मनः मैवं ममाधमस्यापि स्यादेवाच्युतदर्शनं ह्रियमाणः कालनद्या क्वचित्तरति कश्चन ममाद्यामङ्गलं नष्टं फलवांश्चैव मे भवः यन्नमस्ये भगवतो योगिध्येयाङ्घ्रिपङ्कजं कंसोबताद्याकृतमेत्यनुग्रहं द्रक्ष्येऽङ्घ्रिपद्मं प्रहितो मुना हरेः कृतावतारस्य दुरत्ययं तमः पूर्वेतरन् यन्नखमण्डलत्विषा यदर्चितं ब्रह्मभवादिभिः सुरैः श्रिया च देव्या मुनिभिः ससात्वतैः गोचारणायानुचरैश्चरध्वने यद्गोपिकानां कुचकुङ्कुमाङ्कितं द्रक्ष्यामि नूनं सुकपोलनासिकं स्मितावलोकारुणकञ्जलोचनं मुखं मुकुन्दस्य गुडालकावृतं प्रदक्षिणं मे प्रचरन्ति वै मृगाः अप्यद्य विष्णोः मनुजत्वमीयुषो भारावताराय भुवो निजेच्छया लावण्यधाम्नो भवितोपलम्भनं मह्यं ननः स्यात् फलमञ्जसा दृशः य ईक्षिताहं रहितोऽप्यसत्सतोः स्वतेजसापास्ततमोऽभिधा भ्रमः स्वमाययात्मन् रचितैस्तदीक्षया प्राणाक्षधीभिः सदनेष्वभीयते यस्याखिलामीवहभिः सुमङ्गलैः वाचो विमिश्रा गुणकर्मजन्मभिः प्राणन्ति शुम्भन्ति पुनन्ति वै जगद्यास्तद्विरक्ताः शवशोभना मताः स चावतीर्णः किल सात्वतान्वये स्वसेतुपालामरवद्यशर्मकृत् यशो वितन्वन् व्रज आस्त ईश्वरो गायन्ति देवा यदशेषमङ्गलं तं त्वद्य नूनं महतां गतिं गुरुं त्रैलोक्यकान्तं दृशिमन्महोत्सवं रूपं दधानं श्रिय ईप्सितास्पदं द्रक्ष्ये ममासन्नुषसः सुदर्शनाः अथावरूढः सपदीशयो रथात् प्रधानपुंसोश्चरणं स्वलब्धये धिया धृतं योगिभिरप्यहं ध्रुवं नमस्य आभ्यां च सखीन् वनौकसः अप्यङ्घ्रिमूले पतितस्य मे विभुः शिरस्य धास्यं निजहस्तपङ्कजं दत्ताभयं कालभुजङ्गरं हसा प्रोद्वेजितानां शरणेषिणां नृणां समर्हणं यत्र निधाय कौशिकः तथा बलिश्चापजगत्त्रयेन्द्रतां यद्वा विहारे व्रजयोषितां श्रमं स्पर्शेन सौगन्धिकगन्ध्यपानुदत् न मय्युपैष्यत्यरिबुद्धिमच्युतः कंसस्य दूतः प्रहितोऽपि विश्वदृक् योऽन्तर्बहिश्चेतस एतदीहितं क्षेत्रज्ञ ईक्षत्यमलेन चक्षुषा अप्यङ्घ्रिमूले अवहितं कृताञ्जलिं मामीक्षिता सस्मितमार्द्रयादृशा सपद्यपध्वस्तसमस्तकिल्बिषो वोढामुदं वीतविशङ्क ऊर्जितां सुहृत्तमं ज्ञातिमनन्यदैवतं दोर्भ्यां बृहद्भ्यां परिडप्स्यते अथ माम् आत्मा हि तीर्थीक्रियते तदैव मे बन्धश्च कर्मात्मक उच्छ्वसित्यतः
लब्धांगसंगं प्रणतं कृतांजलिं मां वक्ष्यते अक्रूर तदेत्युरुश्रवाः तदा वयं जन्मभृतो महीयसा नैवादृतो यो धिगमुष्य जन्म तत् न तस्य कश्चिद् दयितः सुहृत्तमो न चाप्रियो द्वेष्य उपेक्ष्य एव वा तथापि भक्तान् भजते यथा तथा सुरद्रुमो यद्वदुपाश्रितोऽर्थतः किञ्चाग्रजो मावनतं यदुत्तमः स्मयन् परिष्वज्य गृहीतमञ्जलौ गृहं प्रवेश्यापुतसमस्तसत्कृतं सम्प्रक्ष्यते कंसकृतं स्वबन्धुषु। श्रीशुक उवाच इति संचिन्तयन् कृष्णं स्वफल्कतनयोध्वनि रथेन गोकुलं प्राप्तः सूर्यश्चास्तगिरिं नृपा पदानि तस्याखिललोकपालकिरीटजुष्टामलपादरेणोः ददर्शगोष्ठे क्षितिकौतुकानि विलक्षितान्यब्जयवाङ्गुशाद्यैः तद्दर्शनाह्लादविवृद्धसम्भ्रमः प्रेम्णोर्ध्वरोमाश्रुकलाकुलेक्षणः रथादवस्कन्द्य स तेष्वचेष्टत प्रभोरमून्यङ्घ्रिरजांस्यहो इति देहं भृतामि यानर्थो हित्वा दम्भं भियं शुचं सन्देशात् यो हरेर्लिङ्गदर्शनश्रवणादिभिः ददर्श कृष्णं रामं च व्रजे गोदोहनं गतौ पीतनीलाम्बरधरौ शरदम्बुरुहे क्षणौ किशोरौ श्यामलश्वेतौ श्रीनिकेतौ बृहद्भुजौ सुमुखौ सुन्दरवरौ बालद्विरदविक्रमौ ध्वजवज्राङ्कुशाम्भोजैः चिह्नितैरङ्घ्रिभिर्व्रजं शोभयन्तौ महात्मानौ अनुक्रोशस्मिते क्षणौ उदाररुचिरक्रीडौ स्रग्विणौ वनमालिनौ पुण्यगन्धानुलिप्ताङ्गौ स्नातौ विरजवाससौ प्रधानपुरुषावाद्यौ जगद्धेतु जगत्पति अवतीर्णौ जगत्यर्थे स्वांशेन बलकेशवौ दिशो वितिमिराराजन् कुर्वाणौ प्रभयास्वया यथा मारकतः शैलो रौप्यश्च कनकाशितौ रथात्तूर्णमवप्लुत्य सोऽक्रूरः स्नेहविह्वलः पपातचरणोपान्ते दण्डवद् रामकृष्णयोः भगवद्दर्शनाह्लादबाष्पपद्याकुलेक्षणः पुलकाचिताङ्ग औत्कण्ठ्यात् स्वाख्याने नाशकन्नृप भगवांस्तमभिप्रेत्य रथाङ्गाङ्कितपाणिना परिरेभे अभ्युपाकृष्य प्रीतः प्रणतवत्सलः सङ्कर्षणश्च प्रणतमुपगुह्य महामनाः गृहीत्वा पाणिना पाणी अनयत् सानुजो गृहम् पृष्ट्वाथ स्वागतं तस्मै निवेद्य च वरासनं प्रक्षाल्य विधिवत् पादौ मधुपर्कार्हणमाहरत् निवेद्य गां चातिथये संवाह्य श्रान्तमादृतः अन्नं बहुगुणं मेध्यं श्रद्धयोपाहरद्विभुः तस्मै भुक्तवते प्रीत्या रामः परमधर्मवित् मुखवासैर्गन्धमाल्यैः परां प्रीतिं व्यधात् पुनः पप्रच्छ सत्कृतं नन्दः कथं स्थ निरनुग्रहे कंसे जीवति दाशार्ह सौनपाला इवावयः यो वधेत् स्वस्वसुः तोकान् क्रोशन्त्या असुतृप्खल किं नुस्वित् तत्प्रजानां वः कुशलं विमृशामहे इत्थं सूनृतया वाचा नन्देन सुसभाजितः अक्रूरः परिपृष्टेन जहावध्वपरिश्रमम् श्रीहरये नमः। इति श्रीमद्भागवते महापुराणे दशमस्कन्धे पूर्वार्धे अक्रूरागमनं नाम अष्टत्रिंशत्तमोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।